शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रियः कुरूणाम् अधिपस्य पालनीं प्रजासुवृत्तिं यमयुं तवेदितुं सवर्णिलिङ्गी विदितः समाजयो युधिष्ठिरं द्वैतवनेन नेचरः कृता कृतारिषड्वर्गजयेन मानवीम् कृतारिषड्वण कृतारिषड्वर्गजयेन मानवीं कृतारिषड्वर्गजयेन मानवीम् अगम्यरूपां पदवीं प्रपित्सुना अगम्यरूपां पदवीं प्रपित्सुना अगम्यरूपां पदवीं प्रपित्सुना विभज्य नक्तन्द्रिवमस्ततन्द्रिणा विभज्य नक्तन्दिवमस्ततन्द्रिणा विभज्य नक्तन्दिवमस्ततन्द्रिणा वितन्यते तेन नयेन पौरुषम् वितन्यते तेन नयेन पौरुषम् वितन्यते तेन नयेन पौरुषम् आम्, कृत कृतारिषड्वर्गजयेन एकवाक्यम् एकमेव पदम् मानवीम् अगम्य रूपाम् अगम्यरूपां अगम्य रूपां पदवीं प्रपित्सुना विभज्य आम्, नक्तन्दिवमः नक्तन्दिवम् नक्तन्दिवम् अ- अस्- अस्ततन् अस्ततन्द्रिणा हस्ततन्द्रिणा अस्ततन्द्रिणा वितन्यते तेन नयेन पौरुषम् अम्, वितन्यते वितन्यते विस्तार्यते. So he's one kind of delivering his duty. Kind of. आ, केन वितन्यते Hmm. तेन वितन्यते तेन नयेन Aha. तेन कर्ता नयेन कर्म करणं. So leave नयेन तेन कथं भूतेन कथं भूतेन आम्, आ, अस्ततन्द्रिणा अस्ततन्द्रिणा इतोपि कृतारिषड्वर्गजयेन इतोपि प्रपित्सुना प्रपित्सुः नाम प्राप्तुमिच्छुः. हम्म कां प्रपित्सुना कां प्रपित्सुना पदवीं प्रपित्सुना कथं भूतां पदवीं मानवीं पदवीं इतोपि आम्, नक्तन्दिवम् अगम्यरूपाम् अस्ति खलु तत्रैव. अगम्यरूपाम् हम्म आ, अगम्यरूपां मानवीं पदवीं प्रवित्सुना स्वतन्त्रिणा किं कृत्वा किं कृत्वा आ, आ, विभज्य हम्म, किं विभज्य किं विभज्य नक्तं दिवं विभज्य आ, केन वितन्यते नयेन वितन्यते किं वितन्यते पौरुषम् पौरुषं वितन्यते. तर्हि कृतार्षड्वर्गजयेन अगम्यरूपां मानवीं पदवीं प्रकृत्सुना अस्ततन्द्रिणा तेन नक्तन्दिवं विभज्य नयेन पौरुषं वितन्यते.
कृतारिषड्वर्गजयेन अगम्यरूपां मानवीं पदवीं प्रपित्सुना अतस्ततन्द्रिणा तेन स्ततन्द्रिणा uh, अस्ततन्द्रिणा तेन हम्म नक्तं दिवं विभज्य हम्म नयेन पौरुषं वितन्यते. हम्म हम्म अरे पूर्वस्मिन् श्लोके किमुक्तम् तो नयेन जेतुं जगतीं सुयोधनः इति उक्तं पूर्वं सो इस् इट् ओन्ली वित् नीति आर् इस् देर् एनीथिङ्ग् एल्स् तत्र पौरुषम् इत्यस्य अभिप्रायः कः पुरुषप्रयत्नम् इत्यभिप्रायः नाम केवलं नीतिरेव वा पुरुषप्रयत्नमपि सः किञ्चित् नियोजयति वा इस् ही यूसिङ्ग् हिस् manual human effort to administrate or is he only using niti as means to administrate. So in this shloka he says that no, he is also putting his human effort also. तर्हि सः कथमस्ति कृता अरिषड्वर्गजयेन अरिषड्वर्गः नाम 6 types of enemies. என்னது काम क्रोध लोभ मोह मद मात्सर्य षड्रिप. षड्रिपु रिपु अरि both mean the same, right? काम क्रोध लोभ मोह मद मात्सर्यः इति अरिषड्वर्गः तत् तस्य जयः कृतः अनेन नाम षड्रिपु जयः जितषड्रिपुः इत्यपि वक्तुं शक्यते नाम तेन षडपि ये अन्तः अन्तः ये ये शत्रवः सन्ति अन्तःशत्रवः तेषां जयः तेन कृतः तर्हि तेन सः तत् कृते सति किं भवति सः विनीतः भवति so he'll be humble so indriya vijaya is one of the most prominent things that have to be achieved by a leader in that arishad varga jaya is also very key and because if you don't have this arishad varga what are they kama desire pure desire not the dharmic one right krodha anger lobha stinginess you don't want to give to anyone right moha is strong desire with ignorance even though I mean moha is what you know that something is going to have a negative repercussion but still you want it because you want it that is moha moha mada is what I'm the what you call no one can do anything to me superiority complex mada and a matsarya is not being able to tolerate others development matsarya so if you are having any one of these or all six those are not good qualities if you can get over them then what is the quality that will emerge in a person is Vineetatvam, being humble. Humility is one of the key, gunas for a leader. Okay. तर्हि कृता अरिषड्वर्गजयेन तर्हि तेन कृत अरिषड्वर्गजयः कृतः इत्यनेन सः विनीतः विनीतेन तेन सः कथं कीदृशः सः अगम्यरूपां मानवीं पदवीं प्रपित्सुना प्रपित्सु इस् वाट् प्राप्तुमिच्छुः प्रपित्सुः नाम ही वाण्ट् वाट् डस् ही वाण्ट् पदवीं प्रपित्सुना ही वाण्ट् दट् पदवी इस् वाट् दट् प्लेस् of a king right how is that place how is that padavi how is that that authority it is agamya rupa it is not easy to understand purushamatra dushprapyatvam because it is very complicated okay being a king or
retaining that post is a very complicated thing. And how is it? It is Manavim, Manu Upadishta Sadacharakshunnam. So how to be a king, how to administer. Manu has given a very detailed thing in the Manusmriti. So that is Manavim, Padavim, Saha Pravitsuna. Anantaram Saha King Astatandrina. Tandri is what? Tandri is Alasyam. Alasyam means laziness. Astatandri. That means his laziness has dawned upon. So it has gone. That means he is not lazy. He is very much attentive. Astatandrina tena suyodhanena duryodhanena naktam divam vibhajya. Naktam diva. Naktam means ratri. Diva means what you call in the morning, right? So naktam divam nama ahoratram. Ahoratram vibhajya. So there is a whole timetable given in the Niti Shastra on how does the king has to manage his time, his daily routine. प्रातः किं कर्तव्यं, मध्याह्ने किं कर्तव्यं, सायं किं कर्तव्यं, कदा स्वापः, कदा किं एते भवन्ति खलु किं चाराः, चाराः नाम स्पैस्, तैः सह कदा वार्तालापः कर्तव्यः, किम् आदौ ज्ञातव्यं, किं भोक्तव्यं, कदा भोक्तव्यं. So this is all given in the Niti Shastra. Sarhi, based on that, according to the Niti Shastra, he has divided his day and night. Naktandivam vibhajya nayena paurusham vitanyate. Nayena nama nitya. Nitya paurusham. Paurusham nama purusha akaraha. That means he is performing his duty or human effort. Vitanyate. He is delivering. Okay. कृतारि वर्गजयेन अकारान्त पुंलिंग कृतारि षड्वर्गजय शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं मानवीम् ईकारान्त स्त्रीलिंग मानवी शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम् अगम्यरूपाम् आकारान्त स्त्रीलिंग अगम्यरूपा शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं पदवीम् ईकारान्त स्त्रीलिंग पदवी शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं प्रपित्सुना उकारान्त पुंलिंग प्रपित्सु शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं विभज्य ल्यबन्त अव्ययपदं नक्तन्दिवम् अकारान्त पुंलिंग नक्तन्दिव शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं अस्ततन्द्रिणा इकारान्त पुंलिंग अस्ततन्द्रि शब्दस्य तृतीया नकारान्त इकारान्त पुंलिंग वा स्त्रीलिंग इन प्रत्ययः अस्ततन्द्रिन् नकारान्त पुंलिंग अस्ततन्द्रिन् शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं वितन्यते तनुविस्तारेति धातोः वीत्युपसर्गपूर्वक तनुविस्तारेति धातोः कर्मणि लटि प्रथमपुरुषे एकवचनम् तेन दकारान्त पुंलिंग तच्छब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं नयेन अकारान्त पुंलिंग नय शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं पौरुषं अकारान्त पुंलिंग पौरुष नपुंसकलिङ्ग अकारान्त नपुंसकलिंग पौरुष शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम् कृतारिषड्वर्गजयेन अरीणां षड्वर्गः अरिषड्वर्गः अरिषड्वर्गस्य जयः अरिषड्वर्गजयः कृतः अरिषड्वर्गजयः येन कृतारिषड्वर्गजयः तेन कृतारिषड्वर्गजयेन मनोः इदं मानवी अगम्यं रूपं यस्याः सा अगम्य रूपा नक्तञ्च दिवा च नक्तं दिवम् अस्ता तन्द्रिः यस्य सः तन्द्री
तेन अष्टतन्द्रिणा पुरुषस्य इदं पौरुषम्. Recite the shloka. कृतारिषड्वर्गजयेन मानवीमगम्य रूपां पदवीं प्रपित्सुना विभज्य नक्तं दिवमस्ततन्द्रिणा वितन्यते तेन नयेन पौरुषम्